Namaste, this is Padma from Kanchipuram. I would like to dedicate the Sanskrit Geetam to Captain Vikram Bhatra, who was martyred in the 1999 Kargil war against Pakistan. And his last words were, Jai Mata Di. And I wish those were my last words too. And here is the song. Mrita Picha Chandana Masmindeshi Gramo Gramah Siddhavanam Yatra Chabala Devi Swarupa Bala Sarve Shri Ramah Bala Sarve Shri Ramah Hari Mandiram Idam Akhila Shariram Dhan Shakti जन सेवाये यत्र च क्रीडाये वनराजः धेनुर्माता परमशिवा धेनुर्माता परमशिवा नित्यं प्रातः शिवगुणगानं दीपनुति खलु शत्रुपरा यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः भाग्यविधायिनि चार्जितकर्म यत्र श्रमः श्रियमर्जयति त्यागधनानां तपोनिधीनां गाथां गायति कविवाणी गाथां गायति कविवाणी गंगाजलमिव नित्यनिर्मलं ज्ञानं शंसति यति वाणी यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः यत्र हि नैव स्वदेह विमोहः युद्धरतानां वीराणां यत्र हि कृषकः कार्यरतः सन् पश्यति जीवन साफल्यम् पश्यति जीवन साफल्यम् जीवन लक्ष्यम् नहि धनपदवी यत्र च परशिवपदसेवा यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः धन्यवादः।